नमो नमः। अद्य वयं व्याख्यानस्य लक्षणं विषये पठिष्यामः। व्याख्यानस्य लक्षणं श्लोके अस्ति पदच्छेदः पदार्थोक्ति विग्रहो वाक्य योजना आक्षेपो अत समाधानं व्याख्यानं षड्विधं स्मृतम्। न केवलं अर्थकथनं व्याख्यानं भवति अपितु तस्य पदच्छेदः पदार्थोक्ति विग्रह वाक्य योजनम आक्षेप है समाधानम चे इत्येवम् सोपानानि सन्ति। एतानि समुदितं व्याख्यानं कथ्यते। व्याख्यानस्य षड् भेदा सन्ति। प्रथमे पदच्छेद है, द्वितीय पदार्थोक्ति, तृतीय विग्रह, चतुर्थ वाक्य योजना, पंचमे है आक्षेप है, षष्ठ है समाधानम चे। यदा वयम् व्याकरणशास्त्रस्य सूत्राणाम् अध्ययनं करिष्यामः तर्हि केचन पारिभाषिका शब्दा आगच्छन्ति। तेषां पारिभाषिक शब्दानाम् अर्थज्ञानमपि अस्माकं कृते आवश्यकम् अस्ति। व्याकरणशास्त्रस्य पारिभाषिका शब्दा यथा उपदेशः है, आगमः है, आदेशः है, अनुनासिक है, अनुनासिक है इत्यादयः सन्ति। धन्यवाद है।